श्रीबृहस्पतिस्तोत्रम् श्रीगणेशाय नमः ॐ अस्य श्रीबृहस्पतिस्तोत्रस्य गृत्स्मद अनुष्टुपछन्दः बृहस्पतेर्देवताः बृहस्पति पीथ्ये जपे श्री विनियु बृहस्पतिर्जीव शूराचार्योबर वागिशोधी षणो दीर्घश मश्रु पीतांबर युवा सुधाग्रहाधीशो ग्रहपीडापहारकः दयाकरा सौम्यमूर्तिः सुराचर्यः कुडमल्धुतिः लोकपूज्यो लोकगुरुः नीतिज्ञो नीतिकारकः तारापति चाङ्गीरसो वेदवेद्यापितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान् पठे अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेदशतं मद्योपापं पापं शति यः पूजयेत गुरुदिने पिता गन्दाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडाशान्तिर्भवेत् गुरुः इति श्रीस्कन्दपुराणे बृहस्पतिस्तोत्रं सम्पूर्णम् श्रीबृहस्पति कवचम् अस्य श्रीबृहस्पतिकवचमहामन्त्रस्य ईश्वरऋषिः अनुष्टुपछन्दः बृहस्पतिर्देवताः गम् बीजं श्रीम् शक्तिः क्लिं कीलकम् बृहस्पतिप्रसादसिद्ध्यर्थे जपे विनियोगः अथ ध्यानम् अभीष्टफलदं वन्दे सर्वज्ञं सूरपूजितम् अक्षमालाधरं शान्तम् प्रणमामि बृहस्पतिम् अथ बृहस्पति शिरः पातु ललाटं पातु मे गुरुः सुरगुरुः पातु नेत्रे मे भीष्टदायकः ज्यूहां पा सुराचार्य मे वेद पारग मुखम मे पा सर्व कंठम मे देवता गुरु भुजावांगीरसा पा करो पा शुभ प्रदा स्तनो मे कुक्षिमेशु बलक्षण नाभिं देव गुरु पातु मध्यम पातु सुख प्रदाह कटिं पातु जगत बंधा उरु में पातु आपति जानु जंगे सुराचार्या पादो विश्वात्मका सदा अन्यानि यानि चाण्डानि रक्षन्मे सर्वतो गुरुः फलश्रुतीः इत्येतत्कवचम् दिव्यम् त्रिसन्ध्यं याः पठेन्नराः सर्वान् कामान् आप्नोति सर्वत्र विजयी भवेत् श्री ब्रह्मयामलोकम बृहस्पती कवचं संपूर्ण आपल्या समर्पण मराठी चॅनलचा व्हिडिओ आवडल्यास लाईक सबस्क्राईब व शेअर करायला विसरू नका व नवीन व्हिडिओसाठी बेल ऐकून प्रेस करा धन्यवाद